जय हो। जलस्नानं समर्पयामि नमः। श्रीगणपतिदेवताय जलस्नानं समर्पयामि नमः। चन्दनान्ते चन्दनं समर्पयामि नमः। अक्षतान्ते अक्षतं समर्पयामि नमः। पुष्पान्ते पुष्पं समर्पयामि नमः। वस्त्रान्ते वस्त्रं समर्पयामि नमः। वस्त्रान्ते वस्त्रं समर्पयामि नमः। वस्त्रान्ते वस्त्रं समर्पयामि नमः। ताम्बूलं पुंगीफलं समर्पयामि नमः। श्रीगणपतिदेवताय ताम्बूलं पुंगीफलं समर्पयामि नमः। ताम्बूलं पुंगीफलं समर्पयामि नमः। नैवेद्यं समर्पयामि नमः। नैवेद्यं समर्पयामि नमः। नैवेद्यं समर्पयामि नमः। सुदक्षिणाय समर्पयामि नमः। हरि हरि ओं। नाभ्याश्रितन्तरिक्षोर्गुं शीर्ष्णोर्दोः समवर्तितः पद्भ्यां भूमदर्शितः श्रोता तथा लोकामकल्पयन्नः। बोलो गणेश जी महाराज की जय हो। और विघ्नेश्वरा वरदा सुरप्रियाय लंबोदराय सकला जगदिताय नागाननाय सुते सर्पविभूषिताय पुरीसुताय गणनाथ नमो नमस्ते। बोलो गणेश जी महाराज की जय हो।